ஆன்மீகம் ஆனந்தம் சேனலுக்கு உங்களை அன்போடு வரவேற்கிறேன். வால்மீகி மகரிஷி அருளிய ராமாயணத்தில் சுந்தரகாண்டத்தில் 5வது சர்க்கத்திலுள்ள ஸ்லோகங்களை இந்த பதிவில் நாம் பார்க்கலாம். சுந்தரகாண்டத்தை படிப்பதாலும் கேட்பதாலும் சொல்வதாலும் எண்ணற்ற பலன்களை பெற முடியும். ஓம் ஸ்ரீ குருப்யோ நமஹ. அத சுந்தரகாண்டः அத பஞ்சமः சர்க்கः பவனவிஜயः. ततः समध्यं गतमं शुमन्तं ज्योत्स्नावितानं महदुत्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमताभियान्तं या भाति लक्ष्मीर्भुवि मन्दरस्थां तथा प्रदोषेषु च सागरस्थां तथैव तोयेषु च पुष्करस्थां रराजसा चारुनिशाकरस्थां हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुध्वानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोच शृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्खो महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षपिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्री स्वनाकर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तं चराश्चापि तथा प्रवृत्तां विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रताश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालपन्त्यः तथा पराश्चत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धदानान् जगदप्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरीयातु दानान् ननन्द दृष्ट्वा च सतान् सुरूपान् नानागुणान्नात्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान्
ततो वरार्हासु विशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावां ददर्श तारा इव सुप्रभावाः श्रिया ज्वलन्तीस्त्रपयोपगूढाः निशीतकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यथा विहङ्गा कुसुमोपगूढाः अन्याः पुनर्हन्यतलोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः प्रिया धर्मपरानिविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृतः काञ्चन राजिवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्च सलक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता प्रसमीक्ष्य रामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतहृदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातनी वर्त्मनि सन्निविष्टां रामेक्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसृतास्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेकामिव चन्द्ररेखां पांसु प्रदिग्धामिव हेमरेखां शतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखां सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अथ पञ्चमः सर्गः। हरिः ओम्। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। हरिः ओम्। सर्वं श्रीकृष्णार्पणमस्तु। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ஓம். எண்ணற்ற பலன்களை தரக்கூடிய சுந்தரகாண்டத்தில் 5வது சர்க்கத்தில் உள்ள ஸ்லோகங்களை இந்த பதிவில் நாம் தெரிந்து கொண்டோம். இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காம நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையே பிறக்கட்டும். நன்றி, வணக்கம்.